श्रीसरस्वतीस्तोत्रं या कुन्देन्दुतुषारहारधवला या शुभ्रवस्त्रावृता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्करप्रभृतिभिः देवै सदा वन्दिता सा मां पातु सरस्वती भगवती निःशेषजाड्यापहा सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा सरस्वती त्वयं दृष्ट्या वीणा पुस्तकधारिणीं हंसवाः समायुक्तां विद्यादानकरीं मम प्रथमं भारती नाम द्वितीयं च सरस्वती तृतीयं देवी चतुर्थं हंसवाहिनी पञ्चमं जगतिख्याता षष्ठं वागीश्वरी तथा कौमारी सप्तमं प्रोक्ता अष्टमं ब्रह्मचारिणी नवमं बुद्धिदात्री च दशमं वरदायिनी एकादशं क्षूद्रघण्टा द्वादशं भुवनेश्वरी ब्राह्मी द्वादशनामानि त्रिसन्धं यः पठेन्नरः सर्वसिद्धिकरी तस्य प्रसन्ना परमेश्वरी सामेवसतु जिह्वाग्रे ब्रह्मरूपा सरस्वती इति सरस्वती द्वादशनामसूत्रम् सम्पूर्णम्